श्रीगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। विगतभागे अस्माभिः वालिवधः इत्ययमंशः पाक्षिकतया दृष्टः। तत्र वालिः रामस्य बाणेन मृतप्रायः, अधुना आसन्नमरणश्च। एवं स्थिते वस्तुतः अत्र संशयद्वयं तु अवश्यं भवति समेषां। यतोहि एकत्र वालिवधस्य आवश्यकता वा का? वस्तुतः रामः वालिनः पक्षं स्वीकरोति तर्हि अत्यन्तं लाभान्वितो भवेत्। यतोहि वालिः रावणस्य मित्रम्। एवञ्च वालिनं दृष्ट्वा रावणः बिभेति अपि। तत्र काचित् पूर्वतनी कथा वक्तव्या, किन्तु रावणम् अपेक्षयापि अत्यन्तबलशाली वालिः। यदि कदाचित् रामः वालिनः मैत्रीं प्राप्य वालिः रामपक्षतः रावणं प्रति गत्वा सीतां पृच्छेत्, तर्हि रावणः साक्षात् सीतां पुष्पके उपवेश्य किष्किन्धामेव प्रापयति स्म। यतोहि रावणः वालिनं दृष्ट्वा बिभेति। अत्र काचित् पूर्वतनी घटना वक्तव्या, यत्र वालि रावणयोर्मध्ये कलहः प्रवृत्तः। ततः परं प्रवृत्ते युद्धे रावणः अत्यन्तघोरपराजयं प्राप्य इतः परं वालेः साङ्गत्यं सर्वदा मास्तु इति निश्चितवान्। किन्तु प्रतीकारबुद्ध्या कदाचित् रावणः वालेः सन्ध्याचरणसमये पृष्ठतः तं यदा प्रहारं कर्तुमुद्युक्तः, तदा तदवगम्य वालिः पृष्ठतः आगच्छन् वर्तते यः, सः रावण एव इति ज्ञात्वा रावणस्य पञ्चशिरांसि स्वस्य वामबाहुमूले, अवशिष्टपञ्चशिरांसि दक्षिणबाहुमूले च बद्ध्वा स्वसन्ध्याकार्यं समापितवानिति। एवञ्च सन्ध्याकार्यं समाप्य ततः परं तं स्वप्रासादं प्रति नीत्वा स्वपुत्राय क्रीडनकरूपेण रावणं दशग्रीवं छदि बद्ध्वा वर्तुलाकाररूपेण तं परिभ्रामयति वालिः। एतादृशः शक्तिमान् वर्तते वालिः। अयमेव विषयः रघुवीरगद्ये यदस्माभिः पूर्वतनभागे चर्चितं विपुलभुजशैलमूलनिबिडनिपीडितरावणरणरणकजनक इत्यत्र अस्माभिः तत्र पृष्ठभूमिका का इति अवगन्तुं शक्यते। विपुलभुजशैलमूले निबिडनिपीडित वालिः स्वबाहोः मूलस्थानयोः रावणस्य पञ्चशिरांसि दक्षिणबाहुमूले, अवशिष्टपञ्चशिरांसि वामबाहुमूले च बद्ध्वा तं पीडितवान् इत्ययमंशः अत्र वालिवधप्रसङ्गे श्रीरघुवीरगद्येपि उक्तः। भवतु घटनायामग्रे यदा रावणः छदिबद्धः परिभ्रमति स्म, यदा बाधा असहमाना जाता, इतः परं शोषणं सोढुं न शक्नोमि इति स्थितिः आपतिता रावणस्य, तदानीं वालिना सह समयः कर्तुम् इच्छुकः सन् तं प्रार्थयति वालिनं, भवतु तर्हि अग्निसाक्षितया समयो भवतु इति वालिनः नियमः। पूर्वमपि रामसुग्रीवयोर्मध्ये सख्यम् अग्निसाक्षितया एव प्रवृत्तम्, अधुनापि स एव नियमः। भवतु समयः कः? अत्र अङ्गीकारः कस्मिन् विषये इत्युक्ते अत्र कश्चन श्लोकः अत्यन्तं प्रसिद्धः। इतः परम् आवयोः सख्यम् एवं स्यात् यत्र दाराः पुत्राः पुरं राष्ट्रं भोगाच्छदनमेव च सर्वमेदम् अविभक्तं नौ भविष्यति हरीश्वर। उत्तरकाण्डे अस्य श्लोकस्य प्रस्तावः दृश्यते। भवतु प्रकृतकथाभागमनुसरामश्चेत् वालिः आसन्नमरणः, जीवनस्य अन्तिमक्षणेषु वर्तते सः। तदानीं तस्य केचन प्रश्नाः सन्ति, आक्षेपाः सन्ति। प्रत्येकं सः रामनिन्दारूपेण प्रकटयति। प्रत्येकम् अभियोगस्य समाधानं
श्रीरघुवीरेण श्रीमद् रामायणे उक्तमस्ति। अभियोगाः के, तेषां समाधानानि कानि इति पश्यामः किञ्चित् अत्र। प्रथमः अभियोगः, वयम् उदासीनाः, अर्थात् किष्किन्धावासिनां न कोऽपि हस्तक्षेपः। रावणः सीतां नीतवान् इति सत्यं स्यात्, किन्तु तद्विषये अस्माकं सम्बन्धः नास्त्येव। किन्तु अत्र किष्किन्धायां मद्राज्ये प्रविश्य आवयोः भ्रात्रोः परिवारकलहः अयम्। अत्र तव हस्तक्षेपः कुतः इति प्रथमः अभियोगः। उदासीनेषु यो अस्मासु विक्रमस्ते प्रकाशितः अपकारिषु राजन्, न हि पश्यामि विक्रमं नाहं त्वामभिजानामि, धर्मच्छद्माविसंवृतं विषये वा पुरे वा ते, यदा पापं करोम्यहं तव विषये वा तव पुरे वा, नाहम् अयोध्यां प्रति आगतः, तत्र मम कलहः न समुत्पन्नः, किन्तु मद्राज्ये मत्क्षेत्रे यत्र अहं स्वयं स्वामी राजा अस्मि तत्रैव प्रवृत्तं युद्धमिदम्, अत्र भवतः हस्तक्षेपः कुतः इति आदिमः अभियोगः। अभियोगस्तु समीचीनः। अस्य समाधानं रामेण इत्थमुक्तमिति। इक्ष्वाकूणामियं भूमिः सशैलवनकानना, मृगपक्षिमनुष्याणां निग्रहप्रग्रहावपि, तां पालयति धर्मात्मा भरतः सत्यवान् ऋजुः, धर्मकामार्थतत्त्वज्ञो निग्रहप्रग्रहे रतः, तस्य धर्मकृतादेशा वयमन्ये च पार्थिवाः, चरामो वसुधां कृत्स्नां धर्मसन्तानमिच्छवः। को अर्थः इत्युक्ते, भूवाले इदं राज्यं किष्किन्धाराज्यं भवदधीने स्यात्, किन्तु समग्रा एषा भूमिः, भूमण्डलं सर्वम् इक्ष्वाकूणामधीने वर्तते। अतः भवद्राज्यमपि भूमण्डले अस्तीति कारणतो वा भवन्तः सर्वे अस्माकम् इक्ष्वाकूणां सार्वभौमत्वम् अङ्गीकर्तव्यमेव। एवं सति यत्र अधर्मः प्रवर्तते सर्वत्र भूमण्डले तत्र गत्वा धर्मस्य संस्थापनं कर्तव्यम्, अपराधीनां शिक्षणं, दुष्टशिक्षणं, शिष्टरक्षणं च कर्तव्यम् इति भरतेन आदिष्टाः वयं। भरतेन एषा समग्राया भूमिर्वर्तते, अधुना इक्ष्वाकूणामधीने वर्तते। इक्ष्वाकूणाम् अधुना यः राजा वर्तते भरतः, सः पालयति, सः धर्मात्मा सत्यवान् ऋजुः वर्तते। तेन आदिष्टा वयमग्रे अत्र आगत्य अधर्मः यः वर्तते अत्र तस्य निवारणं कृत्वा शिष्टानां परिपालनं कर्तव्यं, दुष्टानां शिक्षणं भवतु इति यद् आदेशः भरतः वर्तते तस्यैव अनुपालनं कृतं मया, भरतेन आदिष्टोऽहम् इति भावः। अस्य विषयस्य समग्रावगमनाय साम्प्रतिकं किञ्चित् उदाहरणम् उच्यते। अधुना वयं भारते देशे वसामः। भारते अनेकानि राज्यानि सन्ति। तत्र सर्वत्र प्रादेशिकसर्वकारः इति राज्यसर्वकारः, एवञ्च समेषां राज्यानां मिलित्वा केन्द्रसर्वकारः इति व्यवस्था वर्तते। यदि राज्येषु काचित् समस्या भवति तस्य यथाशक्ति राज्यसर्वकारः परिष्कारः विधास्यति, किन्तु केन्द्रसर्वकारस्य केचन नियमाः भवन्ति, तेषाम् उल्लङ्घनं राज्यैः न क्रियते, न कर्तव्यञ्च। यतोहि राष्ट्रस्य समग्रस्य सार्वभौमत्वं किञ्चित् वर्तते। यथा मासद्वयात् पूर्वपर्यन्तम् अस्माभिः कश्मीरराज्ये अन्ये भारतीयाः तत्र भूमिक्रयणं कर्तुं न शक्नुवन्ति। प्रायशः एकवर्षात् पूर्वं, ततः पूर्वम् एषा स्थितिरासीत्, यत्र कश्मीरदेशस्य ध्वजः, संविधानं, राष्ट्रगीतं, राजमुद्रिका इत्यादि ये विषयाः सन्ति तेषां समेषां भिन्नता दृश्यते कश्मीरराज्ये। अस्यां स्थित्यां कश्मीरराज्ये भारतस्य सार्वभौमत्वम् इति वक्तुं नैव शक्यते। यत्र अन्येषां राज्यानां सार्वभौमत्वं सर्वकारीयसंस्था या केन्द्रीयसर्वकारः तस्य सार्वभौमत्वं वर्तते, तत्र तथा कश्मीरराज्ये नासीत्। किन्तु एकवर्षात् पूर्वं
केन्द्रीयसर्वकारेण सोऽपि कश्मीरराज्यमपि भारते अविभाज्यमङ्गं किञ्चित् इति संविधानस्य परिष्कारः कृतः। तदारभ्य कश्मीरराज्यमपि भारते अन्तर्भवति इति स्थितिरागता वर्तते। एवमत्रापि किष्किन्धाराज्ये अस्माकं शासनं प्रचलति। तत्र पुनः इक्ष्वाकूणां हस्तप्रवेशः कुतः इति वालिनः प्रश्नः। किन्तु तस्य समाधानं रामस्य इदं वर्तते यत् समग्रा एषा भूमण्डली भूः वर्तते। भूमेः राजा अधुना भरतः, तस्य सार्वभौमत्वं त्वद्राज्येऽपि प्रचलति। एवं त्वद्राज्ये यद्यपि त्वं राजा असि, तदापि अस्माकं सार्वभौमत्वं भूमण्डले समग्रे भूमण्डले वर्तते इति कृत्वा धर्मसंस्थापनं तत्र सर्वत्र कार्यम् इति भरतेन आदिष्टोऽस्मि। अस्माकम् इक्ष्वाकूणां सार्वभौमत्वधिक्कारः भवता कृतः। अस्य शिष्टरक्षणं कृत्वा दुष्टशिक्षणमपि अस्माकं कर्तव्यमिति कृत्वैव त्वां वालिनं हतवानहम् इति अस्य प्रश्नस्य समाधानं। द्वितीयः अभियोगस्तावत् वयं भवादृशाः नागरिकाः न अपि तु वनचराः वनवासिनः। अत्र अस्माकम् एषा रीतिर्वर्तते, भ्रातुः पत्न्याः अपि उपभोगः अस्माभिः क्रियते। अत्र भवताम् आचारेषु यद्यपि न गण्यते, किन्तु यत् मया कृतं रुमायाः परिग्रहणं तत्र दोषः कोऽपि नास्ति, अस्माकम् एषा रीतिर्वर्तते इति कथयति वालिः। वयं वनचराराम मृगाः मूलफलाशनाः, एषा प्रकृतिरस्माकं पुरुषस्त्वं नरेश्वर। भवत्सदृशाः नागरिकाः न वयम्, अत्र एषा प्रकृतिरस्माकम्, एषा रीतिः वर्तते अस्माकम् इति अस्य कथनस्य तात्पर्यम्। अत्रापि अस्माभिः अवगन्तुं शक्यते, प्रायशः यद्वालिना उच्यते तत् सत्यं स्यात् खलु। अत्र रामेण यत् कृतम्, एतेषां रीतिषु स्व अधिकारप्रकटनं कुतः इत्ययं प्रश्नः समेषाम् अस्माकं भवति। अस्य समाधानमपि श्रीमद्रामायणे लभ्यते। अस्य त्वं धर्माणस्य सुग्रीवस्य महात्मनः रुमायां वर्तसे कामात् स्नुषायां पापकर्मकृत् तद्व्यतीतस्य ते धर्मात् कामवृत्तस्य वानर भ्रातृर्भार्यावमर्षेऽस्मिन् दण्डोऽयं प्रतिपादितः। दण्डः अयं प्रतिपादितः यतो हि त्वं त्वद्भ्रात्रा जीवति सति तस्य भार्यां परिगृहीतवान् रुमाम्। अस्य को अर्थः इत्युक्ते, भवतु एषा प्रकृतिः भवत्सु वर्तते, किन्तु कदा भवतां धर्मः मया न ज्ञातः इति चिन्तितं वा त्वया, जीवति सति, भ्रात्रा जीवति सति तस्य भार्या परिग्रहः दण्डाय कल्पते। किन्तु यदि सः म्रियेत, सा विधवा स्यात्, तदानीं तस्याः परिग्रहणं तस्य अनुमतिर्वर्तते। किन्तु अस्य त्वं धर्माणस्य सुग्रीवस्य महात्मनः रुमायां वर्तसे कामात् स्नुषायां पापकर्मकृत्। स्नुषायां पापकर्मं कृतवान् भवान्, यतोहि एषा रुमाया वर्तते भवत् स्नुषावत् अधुना, यतोहि सुग्रीवः जीवति। एवं द्रक्ष्यामश्चेत् रामः न केवलं मनुष्याणां रीतिः, तेषां प्रकृतिः, तेषा धर्माधर्मविचक्षणा रामस्य वर्तते, अपि तु मृगाणां का प्रकृतिर्वर्तते, तेषां धर्मः कः अधर्मः कः इति विषयेपि अत्यन्तविवेचनपूर्वकतया चिन्तितमस्ति। तदुत्तरमेव तेन एतादृशदण्डः वालिने प्रदत्तः इति अस्माभिः तत्र अवगन्तुं शक्यते। तृतीयः अभियोगः एवम् उपस्थापितः वालिना, पराङ्मुखवधं कृत्वा कोऽत्र प्राप्तस्त्वया गुणः, यदहं युद्धसंरब्धः शरेणोरसि ताडितः। यदाहं युद्धे संरब्धः व्यस्तः, तदानीं शरेणोरसि ताडितः, पराङ्मुखवधं कृतवान्। यदि अधर्मः निरसनीयः,
धर्मसंस्थापनं कर्तव्यं तदानीं मया सह साक्षात् प्रत्यक्षतया योद्धव्यं स्यात्। तर्हि पराङ्मुखवधः यत्कृतः भवता तत् कथं युज्यते इति अस्य अभियोगस्य सारांशः। अस्य समाधानमुच्यते रामेण प्रत्यक्षतया योद्धव्यम् इति नियमः मनुष्याणाम् अस्माकं नागरिकाणां भवति। वने यदा अखेटनाय गच्छामः तत्र सिंहस्य वा मृगस्य वा ग्रहणं कर्तव्यं। तर्हि साक्षात् तत् मृगस्य पुरतः आत्मानं प्रकाशयित्वा तेन सह योद्धव्यम् इति नियमो नास्ति। एवम् अधुना भवान् तु कपिः यत्किमपि उच्यतां मृगविशेषः भवान्। तर्हि त्वद्वधाय मया साक्षात् प्रत्यक्षतया योद्धव्यम् इति नियमो नास्ति। प्रधावितान् वा वित्तस्तान् विस्त्रब्धान् चापि निष्ठितान् प्रमत्तान् अप्रमत्तान् वा नराः मांसार्थिनो भृशं विद्यन्ति मुखाश्चापि न च दोषो अत्र विद्यते यान्ति राजऋषयश्चात्र मृगायां धर्मकोविदाः तस्मात् त्वं निहतो युद्धे मया बाणेन वानर अयुध्यान् प्रतियुध्यान् वा यस्मात् शाकामृगो ह्यसि। अर्थात् जनाः यदा आखेटनाय वनं गच्छन्ति तत्र मृगस्य निग्रहणावसरे स मृगः प्रमत्तो वा अप्रमत्तो वा आसक्तो वा अनासक्तो वा विस्रब्धो वा वित्रस्तो वा धावन् वर्तते वा तिष्ठति वा एकत्र इत्यादिकं न परिशील्यते। साक्षात् गच्छन्ति ये मांसार्थिनो भवन्ति ते साक्षात् यथं कथञ्चित् मृगं मारयन्त्येव। एवम् अत्रापि अहं तु मनुष्यः भवान् तु शाखामृगः। आवयोर्मध्ये तादृशनियमः नास्ति यत्र अहं भवन्तं युद्धे प्रत्यक्षतया सम्मुखीकुर्याम्। एवं यद्मया कृतम् अप्रत्यक्षतया तदत्र युक्तमेव इति स्वकृत्यं समर्थयति रामः। इतोप्यग्रे वालिः अस्य वधस्य प्रयोजनं किम् इति पृच्छति। यत्किञ्चित् कार्यं करोति मनुष्यः तस्य किञ्चित् प्रयोजनं तु अवश्यं स्यात्। उच्यते खलु प्रयोजनमन्तर अथवा प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इति। अत्र भवता किं प्रयोजनं प्राप्तं मन्मारणेन, किं प्रयोजनं साधितं भवता इति पृच्छति। भूमिर्हिरण्यं रूप्यं च विग्रहे कारणानि च अत्र कस्ते वने लाभो मदीयेषु फलेषु वा चर्म चास्ति च मे राजन् निष्पृशन्ति मनीषिणः अभक्ष्याणि च मांसानि सोऽहं पञ्चनखो हतः। चर्मम् अस्ति मांसम् इत्यादीनाम् अपेक्षा भवति यदा कश्चन जनः मृगं मारयति चेत्। तत्र भवतः तु तादृशी स्थितिर्नास्ति यत्र एतादृशप्रयोजनानि अत्र सिद्धेरन्। यतोहि अहं पञ्चनखोऽस्मि इति कथयति। अत्र शास्त्रेषु उच्यते केवलं पञ्चनखाः भक्ष्याः इति। मांसाहारः सनातनधर्मे न सर्वदा निरस्तः निवारितः, किन्तु मांसाहारः केन कदा स्वीकर्तव्यः इत्यत्र नियमो वर्तते। तत्र महाभाष्येऽपि इदमुक्तं पञ्चनखाः भक्ष्याः इति शास्त्रवचनम्। अर्थात् केवलं पञ्चनखयुक्ताः जन्तवः पञ्च सन्ति, तेषामेव भक्षणं कर्तव्यम्, अन्येषां न कर्तव्यम् इति नियमो वर्तते। तेषु पञ्चनखेषु अहं नास्मि, तर्हि मन्मांसं न भोक्तव्यम् इति नियमो वर्तते। मन्मांसस्य मच्चर्मणः मदस्तिनः प्रयोजनं तव नास्ति। तर्हि प्रयोजनमन्तर अथवा प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते इति उक्तिर्वर्तते खलु। तर्हि किमर्थं भवता मारितम् इति अन्यः कश्चन प्रश्नः तस्य समाधानं वदति रामः। यद्यदाचरति श्रेष्ठः तत्तदितरो जनः इति उक्तिर्वर्तते। भवान् न सामान्यः कश्चन जन्तुविशेषः, अपि तु
भवतां किञ्चित् स्थानं वर्तते। त्वं तु महाराजोऽसि, किष्किन्धाराज्यं परिपालयति अधुना। त्वं तु संक्लिष्टधर्मा च कर्मणा च विगर्हितः, कामतन्त्रप्रधानश्च न स्थितो राजवर्त्मनि त्वया न स्थितः। राज्ञा यथा आचरितव्यं तथा भवता न आचरितमस्ति। अस्माकम् अत्र भूम्यामस्यां सार्वभौमत्वं वर्तते। तद्मया पूर्वमप्युक्तं। यः अधर्मं पालयति तस्य निग्रहः अस्माकं धर्मः। ते वयं धर्मविभ्रष्टं स्वधर्मे परमे स्थिताः भरताज्ञां पुरस्कृत्य निगृहीमो यथा नियमः वर्तते तद्वत् यः अधर्मं पालयति तस्य निग्रहः अस्माकं कर्तव्यं, यतोहि वयं भरतेन आदिष्टाः इति कथनस्य अस्य तात्पर्यम्। एवम् आसन्नमरणस्य वालिनः प्रश्नानां समेषां समाधानं दत्त्वा रामः अन्ते कथयति, सूक्ष्मः परमदुर्ज्ञेयः सतां धर्मप्लवङ्गमः हृदिस्थः सर्वभूतानाम् आत्मावेद शुभाशुभम्। आत्मानं प्रमाणं मत्वा यद्भवता गतं तद् धर्मो वा अधर्मो वा इति परिशीलय। आत्मवञ्चनां विना परिशीलयति चेत् तथ्यं स्पष्टं भवति इति अस्य कथनस्य तात्पर्यम्। एवमाहत्य वालिवधस्य 3 प्रयोजनानि सिद्धानि। दुष्टशिक्षणं, शिष्टरक्षणं, धर्मसंस्थापनं चेति। वालिवधे या प्रक्रिया धृता परोक्षतया रामबाणेन सः हन्तव्यः इति तत्रापि 3 कारणानि सन्ति। प्रत्यक्षतया रामेण किमर्थं युद्धं न कृतम् इत्यत्र 3 कारणानि वक्तुं शक्यते। एकं तावत् इक्ष्वाकूणां सार्वभौमत्वधिक्कारः। द्वितीयं कारणं कूटनीतिः। पूर्वमपि अस्माभिः चर्चितं पूर्वतनी या घटना वर्तते, वालिरावणयोर्मध्ये कीदृशः सम्बन्धः वर्तते इति। तत्र समयः इत्थम् अनयोः अग्निसाक्षितया समयः कृतः रावणेन वालिना च। तत्र दाराः पुत्राः पुरं राष्ट्रम्। तत्र सर्वादौ दाराः इति पत्न्यः एव उक्ताः। अनयोः समानं भवेत्। यद्यत् यदा यदा इच्छति तस्य उपभोगः तदा तदा तेन कर्तुं शक्यते इति अस्य समयस्य सारांशः। एवं तर्हि यदि रामः प्रत्यक्षतया वालिना सह युद्धं कर्तुम् उद्युक्तो भवति तर्हि रावणं प्रति सन्देशं प्रेषयित्वा लङ्कायां प्रवृत्तं यद् युद्धम् अग्रे अत्रैव किष्किन्धायामेव प्रावर्तयिष्येत्। तेन असङ्ख्याकानां निरपराधीनां वधः अनिवार्यः स्यात्। अपि च सीता कदाचित् अनयोः बलशालिनोः कूटतन्त्रेण इतोपि शोषिता स्यात्। इदमेकं कारणम्। अन्तिमं कारणं समयाभावः। वनवाससमाप्त्यै इतोपि 6 मासानाम् अवधिरेव अवशिष्टं वर्तते। युद्धं यद्यत्र किष्किन्धायां प्रवर्तेत तर्हि समयनाशः स्यात्, येन पुनः अयोध्याप्राप्तिः विलम्बायते। भरतः प्रायोपवेशं कृत्वा आत्मत्यागं कुर्यात्, परिणामतः राष्ट्रे अराजे जाते सर्वत्र भूमण्डले प्रजाः अनाथाः भवेयुः। इदं महदनर्थं स्यात्। इदं सर्वं निवारयितुमेव रामेण एवं निश्चितं यत् अयं शाखामृगः, परोक्षतया अस्य मारणे न कोऽपि अधर्मः, एवमेव कर्तव्यम्। एषा प्रक्रिया अत्र युज्यते एव इति अस्य प्रश्नस्य समाधानम्। इतोप्यग्रे किष्किन्धाकाण्डे सुग्रीवस्य पट्टाभिषेकः, वालिसंस्कारः, माल्यवत्पर्वतवासः, रामलक्ष्मणयोः वानरसेनायाः सीतान्वेषणम् इत्येमे घट्टाः मुख्याः। एते घट्टाः अग्रिमे भागे चर्चिष्यन्ते। स्वस्ति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।